ಸರ್ವದೇವ ನಮಸ್ಕೃತ ಪಾರ್ವತಿ ಪ್ರಿಯ ವಿಘ್ನೇಶ ಮಮ ವಿಘ್ನ ನಿವಾರಯ ಎಲ್ಲರಿಂದಲೂ ಕೂಡ ಸಂಕಷ್ಟಿಯನ್ನು ಆಚರಿಸೋಕೆ ಸಾಧ್ಯವಾಗೋದಿಲ್ಲ ಕೆಲವೊಬ್ಬರ ಹತ್ತಿರ ಉಪವಾಸ ಪೂಜಾ ಮತಗಳನ್ನ ಮಾಡೋದಕ್ಕೆ ಸಾಧ್ಯವಾಗಲ್ಲ ಆದರೂ ಕೂಡ ಸಂಕಷ್ಟಿಯನ್ನು ಆಚರಿಸಿದ ಪುಣ್ಯ ಫಲ ನಮಗೆ ದೊರೆಯಬೇಕು ಅಂದರೆ ಈ ಮಂತ್ರ ಮತ್ತು ಕತೆ ಮುಖ್ಯವಾಗಿ ಕೇಳಲೇಬೇಕು ಮಂತ್ರಗಳನ್ನು ಆಲಿಸೋದ್ರಿಂದ ವಿಶೇಷ ಫಲ ದೊರೆಯುತ್ತೆ ಅಂಗಾರಕ ಸಂಕಷ್ಟಿಯ ದಿನ ಗಣೇಶನನ್ನ ಪ್ರಾರ್ಥಿಸಿದರೆ ಶ್ರೀ ಗಣೇಶನು ಕಷ್ಟಗಳನ್ನು ನಿವಾರಿಸ್ತಾನೆ ಪಾಪವನ್ನು ನಿವಾರಣೆ ಮಾಡ್ತಾನೆ ಮನಸ್ಸಿಗೆ ಶಾಂತಿ ಸಿಗುವಂತೆ ಮಾಡ್ತಾನೆ ವಿದ್ಯೆ ಆರೋಗ್ಯ ಐಶ್ವರ್ಯ ಧೈರ್ಯ ಹೀಗೆ ವಿಶೇಷ ಫಲಗಳನ್ನು ಅನುಗ್ರಹಿಸ್ತಾನೆ ಕುಜದೋಷ ಅಂದರೆ ಮಂಗಳ ದೋಷ ಶಮನಕ್ಕೂ ಕೂಡ ಈ ಅಂಗಾರಕ ಸಂಕಷ್ಟಿಯು ಉಪಯುಕ್ತ ಅನ್ನುವಂತಹ ನಂಬಿಕೆ ಇದೆ ಮಹಾಗಣಪತಿಯ ಮಂತ್ರಗಳನ್ನು ಕಥೆಯನ್ನು ಆಲಿಸಿದರೆ ವಿಶೇಷ ಫಲಗಳು ದೊರೆಯುತ್ತೆ ಎಲ್ಲ ಕಷ್ಟಗಳಿಂದ ಬಿಡುಗಡೆಯಾಗಿ ಎಲ್ಲ ಸರ್ವ ಸುಖ ಭೋಗಗಳನ್ನು ಅನುಭವಿಸಬಹುದು ಅಂತ ಪುರಾಣಗಳಲ್ಲಿ ಹೇಳಲಾಗಿದೆ ಅಂಗಾರಕ ಸಂಕಷ್ಟಿಯನ್ನು ಮನುಷ್ಯರು ಮಾತ್ರವಲ್ಲ ದೇವತೆಗಳು ಕೂಡ ಆಚರಿಸ್ತಾರಂತೆ ಹೀಗಾಗಿ ಇಂತಹ ಅದ್ಭುತವಾದ ಮಹಾಗಣಪತಿಯ ಆಶೀರ್ವಾದ ನಮ್ಮ ಮೇಲೆ ನಮ್ಮ ಕುಟುಂಬದ ಮೇಲೆ ಇರಬೇಕು ಅಂದರೆ ಮಹಾಗಣಪತಿಯನ್ನು ತಪ್ಪದೆ ಎಂದು ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ತಡ ಮಾಡೋದು ಬೇಡ ಈಗ ಮಂತ್ರಗಳನ್ನು ಪಾರಾಯಣ ಮಾಡೋಣ ಸ್ಕಿಪ್ ಮಾಡದೆ ಪೂರ್ತಿ ಮಂತ್ರಗಳನ್ನು ಪಾರಾಯಣೆ ಮಾಡಿ ಸಂಕಷ್ಟಿಯನ್ನು ಆಚರಿಸದೇ ಕೂಡ सङ्कष्टि आचरिसद फल दोयते ओ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया विनायक विनायकगणादीशा सर्वधेव नमस्कृता पार्वती पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वधेव नमस्कृता पार्वती पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियलग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती प्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्ने मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्ने मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता मम निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवार निवारिला ॐ विनायककणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारिला ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वतीप्रियघ्नेश मम विघ्नम् निवारय ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वधेवनमस्कृता पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वधेवनमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया विनायककणादीशा सर्वधेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वधेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायककणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायककणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्रम् निवारया ॐ विनायककणादीशा सर्वधेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्रम् निवारया ॐ गणाधीशा सर्वधेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियग्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती प्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारय ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारिला ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारिला ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वती पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणादीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया ॐ विनायकगणाधीशा सर्वदेव नमस्कृता पार्वतीप्रियविघ्नेश मम विघ्नम् निवारया प्रियविघ्नेश मम विघ्नम् निवारय